नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलं लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहो। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते। ॐ श्री लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। शुचीपुरन्दराभ्यां नमः। अरुन्धदेवशिष्ठाभ्यां नमः। श्रीसीतारामाभ्यां नमः। इष्टदेवता श्रीलक्ष्मीनारसिंहस्वामिने नमः। ॐ मातृभ्यो नमः, पितृभ्यो नमः, आचार्येभ्यो नमः, सर्वेभ्यो महाजनेभ्यो।